प्रधानमंत्री श्री नरेंद्र मोदी अद्य प्रातः 11:15 आकाशवाण्याः मन की बात कार्यक्रमे जनैः साकं विनिमयीकरिष्यति निजविचारान्। दूरदर्शनस्य आकाशवाण्याः च समस्तासु वाहिनीषु प्रसारयिष्यते एषः कार्यक्रमः। केन्द्र प्रशासनस्य महत्वाकांक्षी योजनायाः मेक इन इंडिया इत्यस्यायाः अद्य जायते 8 वर्षपूर्तिः। अत्रावधौ एफडीआई इति वार्षिक वैदेशिक प्रत्यक्ष निवेशः द्विगुणीभूय $83 मितः जातः। दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च विगत 3 दिवसेभ्यः अनारतं जाजायते वृष्टिः। ऋतुविज्ञान विभागेन अद्यापि अल्पवृष्टेः संभावना प्रकटिता। विदेश मंत्री एस जयशंकरः संयुक्त राष्ट्र महासभायां चीन पाकिस्तानयोः प्राहरत् वाग्बाणान्। असौ आतंकवादम् आश्रित्य कार्यान्वयनार्थं प्रतिबन्ध प्रवर्तनार्थं च संयुक्त राष्ट्रं याचितवान्। प्रावोचत् च यत् भारतं बृहत् दायित्व सम्भालनार्थं सुसज्जम्। विदेश मंत्री डॉक्टर एस जयशंकरः अमेरिकीय वार्ताकारैः साकं द्वैपाक्षिक उपवेशनार्थम् अद्यारभ्य सितंबर 28 यावत् वाशिंग्टन डीसी इत्यस्य करिष्यति यात्राम्। एस जयशंकरः एंटनी ब्लिंकनस्य बाइडेन प्रशासनस्य च अन्यैः वरिष्ठैः अधिकारिभिः सह करिष्यति सम्भाषणम्। इटली देशे नूतन संसद प्रचयनार्थं मतदानम् अद्य। रूस यूक्रेन युद्धस्य छायायां समायोक्ष्यमाणं निर्वाचनमेतत् केवलम् इटली देशाय नैव अपितु यूरोपीय संघस्य कृते अपि सेत्स्यति परीक्षा। हैदराबादे भारत ऑस्ट्रेलियायोः मध्ये अद्य क्रीडिष्यते 20-20 क्रिकेट श्रृंखलाया तृतीया अन्तिमा च स्पर्धा। एकाम् स्पर्धां विजित्य तुल्यतायां वर्तेते उभे अपि दले। अभिवादये, अहमस्मि युवराज भट्टराई। अत्र भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य आकाशवाण्याः मन की बात कार्यक्रमस्य 93तम्यां श्रृंखलायां देशवासिभिः सह निजविचारान् विनिमयीकरिष्यति। एषः कार्यक्रमः अद्य प्रातः 11:15 प्रसारयिष्यते। कार्यक्रमस्य प्रसारणम् आकाशवाण्याः दूरदर्शनस्य च सर्वासु वाहिनीषु वेबफलकेषु न्यूज ऑन एआईआर इति दूरभाषीय चरिष्णुतन्त्रे च भविष्यति। युगपदेव मन की बात कार्यक्रमः आकाशवाण्याः डीडी न्यूज़ वाहिन्याः प्रधानमंत्री कार्यालयस्य सूचना प्रसारण मंत्रालयस्य च यूट्यूब वाहिनीषु अपि साक्षात् प्रसारयिष्यते। केन्द्र प्रशासनस्य महत्वाकांक्षी योजनायाः मेक इन इंडिया इत्यस्याः अद्य 8 वर्षपूर्तिः जायते। प्रधानमन्त्रिणः नरेंद्र मोदिनः नेतृत्वे 14+2000तमे वर्षे मेक इन इंडिया कार्यक्रमः आरब्धः आसीत्। ततः अधुनावधि एफडीआई इत्येषः वार्षिकः वैदेशिक प्रत्यक्ष निवेशः द्विगुणीभूय $83 मितः जातः। $83 मितः जातः अस्ति। 17+2000तमवर्षीयः सार्वजनिक क्रयः मेक इन इंडिया वरीयता आदेशः स्थानीयोद्योगान् नितरां प्रोत्साहितवान्। एतेन देशे व्यापारिक वातावरणम् उत्तमं जातम्। एतेन कार्यक्रमेण देशः प्रमुख वैश्विक विनिर्माण निवेशस्थलत्वेन अपि परिवर्तितः। संयुक्त राष्ट्र महासभायाः 77तमस्य सत्रस्य संबोधनावसरे विदेश मंत्री सुब्रह्मण्यम जयशंकरः चीनं पाकिस्तानं च आक्षिप्तवान्। तेन उक्तं यत् भारतं सततं पारेसीमातङ्कवादेन पीडितमस्ति। वयम् आतङ्कवादं न कथमपि सहिष्यामहे। श्री जयशंकरः आतङ्कवादम् आश्रित्य संयुक्त राष्ट्रं कार्यान्वयनं प्रतिबन्ध प्रवर्तनं च याचितवान्। अवदत् च यत् भारतं बृहत् दायित्व सम्भालनार्थं सुसज्जमस्ति। ध्यानास्पदमस्ति यत् भारतं G20 आतंकवाद रोधी समितेः च अध्यक्षतां करिष्यति।
विदेश मंत्री डॉक्टर सुब्रह्मण्यम जयशंकरः अमेरिकीयैः वार्ताकारैः साकम् उभयपाक्षिकोपवेशनार्थम् अद्यारभ्य सितंबर मासस्य 28 दिनाङ्कं यावत् वाशिंग्टन यात्रायां भविष्यति। श्री जयशंकरः एंटनी ब्लिंकनस्य बाइडेन प्रशासनस्य च अन्य वरिष्ठैः अधिकारिभिः सह अपि विचारणां करिष्यति। विदेश मंत्री एस जयशंकरः अद्य उक्तवान् यत् यूक्रेन संघर्षः समस्तस्य वैश्विक समुदायस्य कृते गंभीरचिन्तायाः विषयः जातः अस्ति। यूक्रेन विषये संयुक्त राष्ट्र सुरक्षा परिषदः उपवेशनस्य विषये श्री जयशंकरः प्रतिपादितवान् यत् अस्य प्रभावः सकल विश्वेन साकं दूरवर्ति क्षेत्रेषु अपि अनुभूयते। विदेश मंत्री उदीरितवान् यत् सर्वाः आक्रामक क्रियाः तत्कालमेव समाप्य सम्भाषण माध्यमेन कूटनीतेः अवलम्बनस्य आवश्यकतां भारतं दृढतया पौनःपुन्येन साम्रेडयति। India is on the side of peace and will remain firmly there. We are on the side that respects the UN Charter and its founding principles. We are on the side that calls for dialogue and diplomacy as the only way out. We are on the side of those struggling to make ends meet, even as they stare at the escalating costs of food, of fuel and fertilizers. It is therefore in our collective interest to work constructively, both within the United Nations and outside, in finding an early resolution to this conflict. देशे अमृतकालस्य अवसरे न्यूयॉर्के इंडिया @75 इति संयुक्त राष्ट्रेण सह सहभागिता कार्यक्रमे विदेशमंत्री डॉक्टर सुब्रह्मण्यम जयशंकरः अवदत् यत् स्वतन्त्रतायाः 75 वर्षपूर्त्यवसरे भारतं न केवलं स्वस्य अपितु वैश्विक आवश्यकतायाः आपूर्तये महत्वपूर्णां भूमिकां निर्वहति। दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च विगतेभ्यः 3 दिवसेभ्यः अनारतं वृष्टिः भवति। ऋतुविज्ञान विभागेन अद्यापि अल्पवृष्टेः संभावना प्रकटिता अस्ति। वृष्ट्या अधिकतमं तापमानं प्रायः 28 डिग्री सेल्सियस् मितम् अपि च न्यूनतमं तापमानं 23 डिग्री सेल्सियस् मितं भविष्यति इति संभाव्यते। सोमवासरे अपि राजधान्याः कतिपयेषु क्षेत्रेषु अल्पवृष्टेः संभावना अस्ति। प्रधानमंत्री श्री नरेंद्र मोदी मंडी हिमाचल प्रदेशे आयोजितां विश्व युवा विजय संकल्प जनसभां संबोधयन् उक्तवान् यत् अमृत कालावसरे विकसित भारत निर्माणस्य संकल्पं युवजनाः करिष्यन्ति पूर्णम्। नूतनं भारतं तीव्रगत्या समस्यानां स्थायी समाधान दिशि नेतृत्वरूपेण समुदेति। प्रधानमंत्री नरेंद्र मोदी मंडी क्षेत्रस्य पड्डल प्रांगणे पारे सहस्रजनानां सम्मर्दं दिल्लीतः एव वर्चुअल इति आभासीय माध्यमेन संबोधयन् उक्तवान् यत् हिमाचल प्रदेशः फार्मा हब इत्यस्य वैश्विकं केन्द्रं भविष्यति। देशे औषधानाम् अपरिष्कृत मूल वनस्पति पदार्थानाम् आत्मनिर्भरतायै प्रचितेषु 3 राज्येषु हिमाचलः एकतमः अस्ति। श्री मोदी उक्तवान् यत् पूर्वम् उत्तर प्रदेशे उत्तराखण्डे च प्रथा आसीत् यत् प्रति 5 वर्षेषु सर्वकारः परिवर्तते स्म। एषा प्रथा उत्तर प्रदेशोत्तराखण्डाभ्याम् उत्खातिता। सम्प्रति हिमाचलस्य जनता अपि एतं विचारम् उत्खातयिष्यति। प्रदेशे पुनः भाजपायाः सर्वकारः रचयिष्यते। श्री मोदी प्रोदितवान् यत् अमृतकाले भारतस्य प्रगतिं वेगवतीं कर्तुं हिमाचले सामर्थ्यमस्ति। अत्रत्याः जनाः भाजपा सर्वकारस्य प्रत्यावर्तनस्य मनः कृतवन्तः सन्ति। 5 साल बाद सरकार बदलने वाली सोच को यूपी और उत्तराखंड के लोगों ने उखाड़ करके फेंक दिया, बदल दिया। मुझे खुशी है कि हिमाचल के लोग, हिमाचल के युवा भी भाजपा सरकार की वापसी का मन बना चुके हैं। हिमाचल के युवा जानते हैं कि साफ नियत के साथ, ईमानदार नियत के साथ हिमाचल का विकास अगर कोई कर सकता है तो सिर्फ और सिर्फ भारतीय जनता पार्टी कर सकती है।
केन्द्रीय गृहमन्त्री अमित शाह 2 दिवसीय बिहार यात्रावसरे सीमाञ्चल क्षेत्रम् अगच्छत्। शनिवासरः सीमासुरक्षाया दृष्टः अतिशय विशिष्टः सिद्धः जातः, यतोहि गृहमन्त्री सुरक्षाबलानाम् अधिकारिभिः साकं महत्त्वपूर्णम् उपवेशनं कृतवान्। गृहमन्त्री अमित शाह किशनगञ्जे भूरि कार्यक्रमेषु सहभागितां कृतवान्। शाहेन दिनस्य आरम्भः नगरे साम्प्रदायिक सौहार्दस्य कृते प्रसिद्धे बूढी मन्दिरे पूजार्चनेन सह विहितः। तदनु असौ भाजपा नेतॄणाम् उपवेशने सम्मिलितः अभवत्। सुरक्षाबलस्य 5 सीमारक्षणस्थात्राणाम् उद्घाटनमपि शाहेन कृतम्। ततश्च सीमासुरक्षाबलस्य, सशस्त्रसुरक्षाबलस्य, भारत-तिब्बत-बलस्य च महानिदेशकानाम् उपवेशने सीमासुरक्षायाः समीक्षां विहितवान्। अंकिता भण्डारी हत्याकांड प्रकरणे समस्ते उत्तराखण्डे आक्रोशस्य दुःखस्य च वातावरणमस्ति। हत्याकाण्डे संलिप्तस्य आरोपितस्य पुलकित आर्यस्य अग्रजः अंकित आर्यः उत्तराखण्ड सर्वकारेण पश्चवर्ती वर्ग आयोगस्य उपाध्यक्षपदात् अपाकृतः अस्ति। समाज कल्याण विभागस्य पक्षतः एतत् सम्बद्धः आदेशः ख्यापितः अस्ति। साकमेव तत्पिता चापि भाजपा दलात् निस्सारितः अस्ति। पुलकित आर्यस्य अस्मिन् जघन्य अपराधे संलिप्तेः सूचनानन्तरम् एतत् कार्यान्वयनं विहितमस्ति। अपि च अंकिता भण्डारी हत्या प्रकरणे जनानाम् आक्रोशं निध्याय मुख्यमन्त्रिणः धामिनः आदेशे भाजपा दलस्य नेतुः पुत्रस्य रिसोर्ट इति उपहारालयः बुल्डोजर यानेन ध्वस्तीकृतः। एषः रिसोर्ट इति उपहारालयस्य स्वामी पुलकित आर्यः राज्यस्य पूर्वमन्त्रिणः विनोद आर्यस्य पुत्रः अस्ति। इटली देशे नूतन संसत् प्रचयनार्थम् अद्य मतदानं भवति। रूस यूक्रेन युद्धस्य छायायां समायोक्ष्यमाणम् एतत् निर्वाचनं केवलम् इटली देशाय न अपितु यूरोपीय संघस्य कृते अपि परीक्षा सेत्स्यति। भारत ऑस्ट्रेलिया दलयोः मध्ये अनुवर्तमानायाः 20-20 इति क्रिकेट स्पर्धा मालिकायाः तृतीयम् अन्तिमं च द्वन्द्वम् अद्य हैदराबादे आयोज्यते। द्वन्द्वं सायं 7 वादने आरप्स्यते। उभे अपि दले एकं द्वन्द्वं विजित्य श्रृङ्खलायां सम्प्रति तुल्यबले वर्तेते। इंग्लैंड लॉर्ड्स क्रीडांगणे आयोजिते तृतीये एकदिवसीय अन्ताराष्ट्रिय क्रिकेट द्वन्द्वे भारतीय महिला दलेन इंग्लैंडं 16 धावनाङ्कैः पराजितम्। अथ च स्पर्धात्रयात्मिका श्रृङ्खला अपि स्वायत्तीकृता। अपरतः क्रिकेट क्रीडा प्रवीणायाः झूलन गोस्वामिनः एतत् अन्तिमम् अन्ताराष्ट्रियं द्वन्द्वमासीत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।